अथ गोप्रार्थना। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितं। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितं। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितं। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितं। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितं। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत्सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत्सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत्सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत्सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत्सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव। गवां प्रशस्यते वीर सर्वपापहरं शिवम्। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः। घृतनद्यो घृतावर्तास्तामे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितम्। घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। गावो ममाग्रतो नित्यं गावाः पृष्ठत एव च। गावो मे सर्वतश्चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपेत् सायं प्रातश्च पुरुषः सदा। यदह्नात् कुरुते पापं तस्मात् स परिमुच्यते।